परस्तस्मात्तु भावोऽन्यः अव्यक्तो व्यक्तात् सनातनः। यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति। परः तस्मात् तु भावः अन्यः अव्यक्तः अव्यक्तात् सनातनः। यः सः सर्वेषु भूतेषु नश्यत्सु न विनश्यति। परस्तस्मात्तु भावोऽन्यः। परस्तस्मात्तु भावोऽन्यः। अव्यक्तो व्यक्तात् सनातनः। अव्यक्तो व्यक्तात् सनातनः। यः स सर्वेषु भूतेषु। यः स सर्वेषु भूतेषु। नश्यत्सु न विनश्यति। नश्यत्सु न विनश्यति। परस्तस्मात्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः। परस्तस्मात्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः। यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति। यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति। परस्तस्मात्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः। यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति। परस्तस्मात्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः। यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति।